ओम श्रीं ह्रीं क्लीं ग्लौं गं गणपतये नमः वरवरद सर्वजनं मे वशमोनय स्वाहा। ओम ऐं ह्रीं श्रीं श्रीमात्रे नमः शिवशक्त्यै गुरुपिण्यै ओं नमः शिवाय। ओम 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 श्री गुरुभ्यो नमः। मगलिचल्ल वेणुगोपाल दत्तात्रेय स्वामिने ओं राम ओं जां ऐं ओं रां धूं त्रं ओं नमः शिवाय वेणु दत्तात्रेय नमः। ओं ऐं द्रौब्रं श्रीं वेणु दत्तलक्ष्मी देव्यै नमः। ओम ह्रीं रां ह्रीं रां विष्णुदत्तयेन कमलाल श्रीमेरुचक्रमान ओं श्रीमात्रे नमः। ओम श्री मोहोल्ललिताम्ब नमः। ओम नमः शिवाय। శ్రీ శివ శివాని గణపతి కార్తికేయ హృదయ స్తోత్రావళి. శ్రీ శివ హృదయం అస్య శ్రీ ఈ శివ హృదయ స్తోత్ర మహామంత్రస్య వామదేవ ఋషిః పంక్తైశ్చందః తేషాంబ సదాశివదేవతాః ఓం వేదం నమః శక్తిః శివాయేతి కీలకం మమ చతుర్వర్గఫలాప్తయే శ్రీసాంబ సదాశివహృదయ మంత్రజపే వినియోగः. ఋష్యాదిన్యాసः వామదేవ ఋషుభ్యో నమః శిరసి పంచైశ్చందసే నమః ముఖే శ్రీసాంబ సదాశివాయ దేవతాయై నమః హృది ఓం బీజాయ నమః గుహ్యే నమః శక్తయే నమః పాదయో శివాయేతి కీలకాయ నమః నాభో వినియోగాయ నమః ఇది కర సంపుటే కరన్యాసః. ఓం సదాశివాయ అంగుష్టాభ్యాం నమః నం గంగాధరాయ తర్జనీభ్యాం నమః మం మృత్యుంజయాయ మధ్యమాభ్యాం నమః సిం శూలపాణయే అనామికాభ్యాం నమః వాం వినాగపాణయే కనిష్ఠికాభ్యాం నమః యం ఉమాపతయే करतलकरपृष्ठाभ्यां नमः अंगन्यासः. ओम सदाशिवाय हृदयाय नमः नं गंगाधराय शिरसे स्वाहा मम मृत्युंजयाय विकायै वसत सिं शूलपाणये कवचाय हुं वां विनागपाणये नेत्रत्रयाय वौषट यम उमापतये अस्राय भट् भूर्भुवस्सुवरोमिति दिग्बन्धः. ध्यानं वामाङ्कन्यस्तवानेतरकरकमलायास्तदा वामहस्तः न्यस्तारक्तोत्पलायास्तनपरिविलसद्वामहस्तप्रियायाः सर्वाकल्पाभिरावो धृतपरशु मृगाभीष्टदः काञ्चनाभः येयः पद्मासनस्तस्मरललितवपुः सम्पदे पार्वतीशः. स्तोत्रम् ॐ प्रणवो मे सरः पातु मायाबीजं शिखां मम प्रासादो हृदयं पातो नमो नाभिं सदावतो लिंगं मे शिवः पायादष्टान्नं सर्वसन्दिशो ध्रुवः पादयुगं पातो कटिं माया सदावतो नमः शिवाय कण्ठं मे शिरो माया सदावतो त्यक्तस्य शक्यस्तान्न सदा पायादापादपतलमस्तकम् अर्वदिक्षु च वर्णव्याहृत् पञ्चान्नः पापनाशनः वाग्बीजपूर्व पंचान्नो वाचां सिद्धिं प्रयच्छतो लक्ष्मीं दशतु लक्ष्यार्धकामाद्य काममिच्छतो परापूर्वस्तु पंचान्नः परलोकं प्रयच्छतो मोक्षां दिशतु ताराद्यः केवलं सर्वदावतो चक्षरे सहितं शम्भोः त्रिजवं सम्प्रयच्छतो सौभाग्यविद्यासहितः सौभाग्यं मे प्रयच्छतो षोडशी संपुटतः शम्भो सर्वदा मां प्ररक्षतो एवं द्वादश भेदानि विद्याया सर्वदावतो सर्वमन्त्रस्वरूपश्च शिवः पायान्निरन्तरम्
यन्त्ररूपः शिवः पातु सर्वकालं महेश्वरः शिवस्य पीठं मां पातु गुरुपीठस्य दक्षिणे वामे गणपतिः पातु श्रीदुर्गा परतोऽवतु क्षेत्रपालः पश्चिमेतो सदा पातु सरस्वती आधारशक्तिकालाग्ने रुद्रो माण्डूकसंहितः आदिकूर्मो वराहश्च अनन्तः पृथिवी तथा एतान् मां पातु पीठादः स्थिताः सर्वत्र देवताः महार्णवे जलमये माम् आयादमृतान्नवः रत्नद्वीपे च मां पातो सप्तद्वीपेश्वरस्तदा तदा हेमगिरिः पातो गिरिकाननभूमिषु मां पातु नन्दनोद्यानं वापिकोद्यानभूमिषु कल्पवृक्षः सदा पातु मम कल्पसहेतुषु भूमौ मां पातु सर्वत्र सर्वदा मणिभूतलं सुखं मे पातु देवस्य रत्ननिर्मितमण्डपम् आसने सैन्ये चैव रत्नसिंहासनं तथा धर्मं ज्ञानं च वैराग्यमैश्वर्यं चानुगच्छतु अदाज्ञानमवैराग्यममनैश्वर्यं च नश्यतो तत्परजस्तमश्चैव गुणान् रक्षन्तु सर्वदा मूलं विद्या तथा गन्धो नालं पद्मं च रक्षतो पत्राणि मां सदा पातो केसरः कन्निकावतो मण्डलेषु च मां पातो सोमसूर्याग्निमण्डलम् आत्मात्मानं सदा पातो अन्तरात्मान्तरात्मान्तरात्मकं पातु मां परमात्मापि ज्ञानात्मा परिरक्षतो वामा ज्येष्ठा तदा श्रेष्ठौ रौद्रे काली तथैव च कलपूर्वा विकर्णी बलपूर्वा तथैव च बालप्रमथनी चापि सर्वभूतदमन्यथः नमन्यथा मनोन्मनी च नवमी एता मां पातु देवता योगपीठः सदा पातु शिवस्य परमस्य मे श्रीशिवो मत्सकं पातु ब्रह्मरन्ध्रमुमावतो हृदयं पातु शिरः पातु शिरो मम शिखा सदा पातु कवचं कवचोऽवतो नेत्रत्रयं पातु हस्तौ अस्त्रं च रक्षतु ललाटं पातु हृल्लेखा गगनं नासिकावतु प्राकागण्डयुगं पातु वोष्ठौ पातु कराळिकः जिह्वां पातु महेश्वासो गायत्री मुखमण्डलं तालुमूलं तु सावित्री जिह्वामूलं सरस्वती वृषध्वजः पातु कण्ठं क्षेत्रपालो भुजौ मम खण्डेश्वरः पातु वक्षो दुर्गा कुक्षिं सदावतु स्कन्दो नाभिं सदा पातु नन्दे पातु कटिद्वयं पार्श्वौ विघ्नेश्वरः पातु सेनापतिर्बलिं ब्राह्मी लिङ्गं सदा पायादशिताङ्गादिभैरवाः गुरुभैरवयुक्ता च कुकुदं पायान्महेश्वरः खण्डयुक्ता च कौमारी चोरुयुग्मं च रक्षतो वैष्णवे क्रोधसंयुक्ता जानुयुग्मं सदावतो उन्मत्तयुक्ता वाराही जङ्घायुग्मं प्ररक्षतो कपालयुक्ता महेन्द्री गुल्भौमे परिरक्षतो चामुण्डा भीषणयुता पादपृष्ठे सदावतो संहारेण युता लक्ष्मी रक्षेत्पादतले उभे पृथगस्थौ मातरस्थो नकान् रक्षन्तु सर्वदा रक्षन्तु रोमकूपाणि असिताङ्गादिभैरवाः वज्रहस्तश्च माम् आयादेन्द्रः पूर्वे च सर्वदा आग्नेयां दिशि मां पातु शक्तिहस्तो अनलो महान् दण्डहस्तो यमः पातु दक्षिणादिशि सर्वदा नैर्ऋते खड्गहस्तश्च नैर्युत्यां दिशि रक्षतो प्रतीच्यां वरुणः पातु पाशहस्तश्च मां सदा वायव्यां दिशि मां पातु ध्वजहस्तः सदा गतिः उदीच्यां तु कुबेरस्यो गदाहस्तप्रतापवान् कोलपाणि शिवः पायादीशान्यां दिशि मां सदा कमण्डलुधरो ब्रह्मा वोर्ध्वं मां परिरक्षतो अधस्माद् विष्णुरव्यक्तश्च चक्रपाणिः सदावतो ॐ ह्रौं ईशानो मे शिरः पायात् ॐ ह्रैं मुखं तत्पुरुषोऽवतो ॐ ह्रौं अघोरो हृदयं पातु ॐ ह्रीं
ह्रीं वामदेवस्तु गुह्यकम् ॐ ह्रां सज्जो जातस्तु मे पादौ ॐ ह्रां ह्रीं ह्रूं ह्रैं ह्रौं ह्रः पातु मे शिखां फलश्रुते अनुक्तमपि यत्स्थानं तत्सर्वं शङ्करोऽवतु इति मे कथितं नन्दिन् शिवस्य हृदयं परं मन्त्रयन्त्रस्तदेवानां रक्षणात्मकमद्भुतं सहस्रावर्तनात् सिद्धिं प्राप्नुयान्मन्त्रवित्तमः शिवस्य हृदयेनैव नित्यं सप्ताभिमन्त्रितं तोयं पित्तेप्सितां तोयं पीत्वेप्सितां तोयं पीत्वेप्सितां सिद्धिं मण्डलाल् लभते नरः वन्द्यापुत्रवती भूयाद्रोगे रोगात् विमुच्यते चन्द्रसूर्यग्रहे नद्यां नाभिमात्रोदके स्थितः मोक्षान्तः प्रजेपेद्भक्त्या सर्वसिद्धीश्वरो भवेत् रुद्रसङ्ख्या जपाद्रोगी निरोगी जायते क्षणात् उपोषितप्रदोषे च श्रावण्यां सोमवासरे शिवं सम्पूज्य यज्ञेन हृदयं तत्परो जपेत् रुद्रमेषु च रोगेषु वातपित्तज्वरेषु च त्रिसप्तमन्त्रितं तोयं पीत्वारोग्यमवाप्नुयात् नित्यमष्टोत्तरशतं शिवस्य हृदयं जपेत् मण्डलाल् लभते नन्दिं सिद्धिदं नात्र संशयः किं बहुक्तेन नन्देश शिवस्य हृदयस्य च जपित्वा तु महेशस्यावाहनत्वमवाप्स्यसि इति श्रीलिङ्गपुराणे उत्तरभागे वामदेवनन्देश्वरसंवादे शिवहृदयस्तोत्र निरूपणं नाम अष्टषष्टितमोऽध्यायः समाप्तः। ॐ नमः शिवाय। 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 श्री महात्रिपुर सुंदरी हृदय अद्य करिष्ये नमः। वंदे सिंदूरवर्णाभं वामोरुण्यस्थलवल्लभं इक्षुवारिधि मध्यस्थामिभराजमुखं महः गम्भीरलहरीजालगण्डूषितदिगन्तरः नव्यान्मामम् अमृताम्भोधे अनर्घमणिसंयुतः मध्ये तस्य मनोहारी मधुपारवमेधुरं प्रसूनविगलन्माध्वी प्रवाहपरिपूरितं किन्नरीगानमेदस्वी क्रीडाकन्दरातन्तुरं काञ्चनद्रुमधूलीभिः कल्पिताबालवद्ध्रुवं मुग्धकोकिलनिक्वाणमुखरीकृतजिन्मुखं मन्दारतरुसन्तानमञ्जरी पुञ्जपिञ्जरं नासानाडिं धमस्मेरनमेरु सुममौ सौरभम्
आवृन्तहसिताम्भोजदीव्यद्विभ्रमदीर्घिकं मन्दरक्तसुखीदस्तमातुलुङ्गफलान्वितं सविदस्यन्दमानभ्रसरित्कल्लोलवेल्लितं प्रसूनपांसु स्वरसौरभ्य पश्यतो हरमारुतं वकुलप्रसवाकीर्णं वन्दे नन्दनकाननम् तन्मध्ये नीपकान्तारं तरणिस्तम्भकारणं मधुपालिविमद्दालीकलक्वाणकरं वितं कोमलश्वसनाधूता कोरको धतधूलिभिः धूलिभिः सिन्धूरितनभो मार्गं चिन्तितं सिद्धवन्तिभिः मध्ये तस्य मरुन्मार्गालं मरुन्मार्गलं विमाणिक्यतोरणम् शाणोल्लिखितवैधूर्यक्लुप्तसालसमाकुलं माणिक्यस्तम्भपटलीमयूखव्याप्तजिक्तटं पञ्चविंशतिसालाढ्यां नमामि नगरोत्तमं तत्र चिन्तामणिगृहं तडित्कोटिसमुज्ज्वलं नीलोत्पलसमाकीर्णानिर्योगशतसङ्कुलं सोमकान्तमणिक्लुप्तसोपानोद्भासिवेदिकं चन्द्रशालाचरत्येतु असमानीधनभोन्तरं गारोत्मतमणिक्लुप्तमण्डपव्यूहमण्डितं नित्यसेवापरां मत्या निबिडद्वारशोभितम् अधिष्ठितं द्वारपालैरचितोमरपाणिभिः नमामि नाकनारीणां सान्द्रसङ्गीतमेधुरं तन्मध्ये तरुणार्काभं तप्तकाञ्चननिर्मितं चक्रादिमद्वारपालैः सन्ततं परिवेष्टितं चतुष्षष्टिमहाविद्याकलाभिरभिसंवृतं रक्षितं योगिनी वृन्दैरत्नसिंहासनं भजे मध्ये तस्य मरुच्छेव्यं चतुर्द्वारसमुज्ज्वलं चतुरस्रत्रिरेखाढ्यां चारुत्रिवलयान्वितं फलादलसमायुक्तं कनदष्टदलान्वितं चतुर्दशारसहितं दशार वितयान्वितम् अष्टकोणयुतं दिव्यमग्निकोणविराजितं योगिभिर्पूजितं योगी योगिनी गणसेवितं सर्वदुःखप्रशमनं सर्वव्याधिविनाशनं विषज्वरहरं पुण्यं विविधापद्विदारणं सर्वदारिद्र्यशमनं सर्वभूपालमोहनम् आशाभिपूरकं दिव्यमच्चकानामहर्निशम् अष्टादशसुमन्माढ्यं चतुर्विंशतिसन्धिनं श्रीमद्बिन्दुगृहोपेतं श्रीचक्रं प्रणमाम्यहं तत्रैव बैन्धवस्थाने तरुणादित्यसन्निभं पाशाङ्कुशधनुर्बाणापरिष्कृतकराम्बुजम् पूर्णेदुबिम्बवदनं पुल्लकपुल्लपङ्कजलोचनं कुसुमायुधशृङ्गाराकोदण्डकुटिलभ्रुवं चारुचन्द्रकलोपेतं चारुचन्द्रकलोपेतं चन्दनागुरुरूषितं मन्दस्मितमधुकाली किञ्जल्कितमुखाम्बुजम् आटीरतिलकोद्भासी पालस्थलमनोहरम् अनेककोटिकन्दर्पलावण्यमरुणाधरं तपनीयं सुखधरं दारुण्यश्रीनिषेवितं कामेश्वरमहं वन्दे कामितार्थप्रदं नृणां तस्याङ्कमध्यमासीनां तप्तहाटकसन्निभां माणिक्यमुकुटच्छायामण्डलारुणजिङ्मुखां कलवेडी कनत्पुल्लकक्लारकुसुमोज्ज्वलं ज्वलां गुरुराजकृतोत्तं सामुत्पलश्यामलालकं
चतुर्थे चन्द्रसच्छात्रपालरेखा परिष्कृतां कस्तूरी तिलकारूढा कमनीयललन्तिकां प्रोलता श्रीपराभूता पुष्पायुधशरासनां नालीकदलदाया दायादनयनत्रयशोभिताम् अरुणारससम्पूर्णकटाक्षहसितोज्ज्वलां भव्यमुक्तामणिचारुणासामौक्तिकवेष्टितां कपोलयुगली नृत्यकर्णताटङ्कशोभितां माणिक्यवाली मयूखारुणजिन्मुखां परिपक्वसुबिम्बा पाटलाधरपल्लवां मञ्जुलाधर पर्वस्पर्वस्त मन्दस्मितमनोहरां द्विखण्डद्विजराजाभागण्डद्वितयमण्डितां धरपुल्ललसद्गण्डधवलापूरिताननां पचेलिमेन्दुसुषमा पाटच्छरमुखप्रभां सुन्दराकाङ्क्षिहसिता कम्बुबिम्बोकडम्बरां कस्तूरीकर्दमा श्यामा कन्दरामूलकन्दरां वामां शिखरोपान्तव्यालम्भी जनवेणिकां मृणालकाण्डदायादं मृदुबाहुचतुष्टयाम् मणिकेयूरयुगलीमयूखारुणविग्रहां करमूललसद्रत्नकङ्कणक्वाणपेशलां करकान्तिसमाधूता कल्पानोकः पल्लवां पद्मरागोर्मिखा श्रेणीभासुराङ्गुलिपालिकां पुण्ड्रकोदण्डपुष्पास्त्रापाशाङ्कुशलसत्करां सप्तकाञ्चनकुम्भासरमण्डलमण्डितां घनस्तनतटे क्लुप्ता काश्मीरक्षोदपाटलां कूलङ्कषकुचस्फारतारहाराभिराजितां चारुकौसुम्बकूर्पासनच्छन्नवक्षोजमण्डलां नवनीलघनश्यामा रोमराजिविराजितां लावण्यसागरावर्तानिभनाभिविभूषितां डिम्बमुष्टितलग्राह्यमज्जयुष्टमज्जयष्टिमनोहरां नितम्बमण्डलाभोगानिक्वणन्मणिमेखलां सञ्जारुणक्षौमपठे सञ्चन्नजगनस्थलां घनोरुहकाङ्क्षिहसितकदलीकाण्डविभ्रमां जानुसम्पुटकद्वन्द्वजितमाणिक्यदर्पणां जङ्घायुगल सौन्दर्यविजितानङ्गकाहलां प्रपदाच्छाय सन्तानजितप्राचीनकच्छपां नीरजासनकोटीरनिकृष्टचरणाम्बुजां पादशोभापराभूतापाकारितरुपल्लवां चरणाम्बोजसिञ्जानमणिमञ्जीरमञ्जुलां विभुधेन्द्रवधूत्सङ्गाविन्यस्तपदपल्लवां पार्श्वस्थभारतीलक्ष्मीपाणिचामरवीचितां पुरतो नाकनारीणां पश्यन्तीं नृतमद्भुतम् भ्रूतञ्चलसम्भूता पुष्पायुधपरम्परां प्रत्यग्र यौवनोन्मत्त परिफुल्लविलोचनां ताम्रोष्टीं तरलापाङ्गीं सुनासां सुन्दरस्मितां चतुरद्रध्रुवोदारां चाम्पेयोद्गन्धिकुन्दकुन्तलां मधुस्नपितं बुद्धिकमधुरालापपेशलां शिवां षोडशवार्षिकां शिवाङ्कतलवासिनीं चिन्मयीं हृदयां भोजे चिन्तये ज्ञापकोत्तमः इति त्रिपुरसुन्दर्या हृदयं सर्वकामदं सर्वदारिद्र्यशमनं सर्वसम्पत्प्रदं नृणां तापज्वरार्तिशमनं तरुणीजनमोहनं
महाविषहरं पुण्यं माङ्गल्यकरमद्भुतम् अपमृत्युहरं दिव्यमायुष्य श्रीकरं परम् अपवर्गैकनिलयमवनीपालवस्यदं हठचिद्यानरत्नः प्रातः सायमतन्द्रितः न विषादै स च पुमान् प्राप्नोति भुवनत्रयम् इति श्रीमहात्रिपुरसुन्दरी हृदयं सम्पूर्णम्। ॐ श्रीमहात्रिपुरसुन्दरी देव्यै नमः। ॐ ऐं ह्रीं श्रीं श्रीमात्रे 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 नमः। ॐ गं गं गणपतये नमः। गणेशहृदयं श्रीगणेशहृदयं मज्जगरिष्ये नमः। शिव उवाच गणेशहृदयं वक्ष्ये सर्वसिद्धिप्रदायकं साधकाय महाभागा शीघ्रेण शान्तिदं परम्। अस्य श्री गणेशहृदयस्तोत्रमन्त्रस्य शम्भुर्ऋषिः नानाविधानि छन्दांसि श्रीमत्स्वानन्देशो गणेशो देवता गमिति बीजं ज्ञानात्मिका शक्तिः नादः कीलकम् श्रीगणपति प्रीत्यर्थमभीष्टसिद्ध्यर्थं दिपे विनियोगः गां गीमिति न्यासः ध्यानं सिन्दूराभं त्रिनेत्रं पृथुतरजठरं रक्तवस्त्रावृतं तं पाशं चैवाङ्कुशं रदनमभयदम् पाणिभिः सन्दधानं सिद्ध्या बुद्ध्या च श्लिष्टं गजवदनमहं चिन्तये ह्येकदन्तं नानाभूषाभिरामं निजजनसुखदं नाभिशेषं गणेशम्। ॐ गणेशमेकदन्तं च चिन्तामणिं विनायकं शुण्ठिराजं मयूरेशं लम्बोदरं गजाननं हेरम्बवक्रतुण्डं च ज्येष्ठराजं निजस्थितम् आशापूरं तु वरदं विकटं धरणीधरं सिद्धिबुद्धिपतिं वन्दे ब्रह्मणस्पति संहितं माङ्गल्येशं सर्वपूज्यं विघ्नानां नायकं परम्। एकविंशतिनामानि गणेशस्य महात्मनः अध्ययन संयुताङ्गेव हृदयं परिकीर्तितं गकाररूपं विविधं चराचरं गणनकारकं ब्रह्म सदा परात्परं तयोस्थितास्तस्य गणा प्रकीर्तिता गणेशमेकं प्रणमाम्यहं परं मायास्वरूपं तु सदैकवाचकं दन्तः परो मायिकरूपधारकः योगे तयोरेकरदं सुमानिनी सुमानि निधीस्तं नतोऽहं जनभक्तिलालसम् चित्तप्रकाशं विविधेषु संस्थं लेपावलेपादिविवर्जितं च भोगैर्विहीनं स्वधभोगकारकं चिन्तामणिं तं प्रणमामि नित्यं विनायकं नायकवर्जितं प्रिये विशेषतो नायकमीश्वरात्मनां निरङ्कुशं तं प्रणमामि सर्वदं सदात्मकं भावयुतेन चेतसा। वेदाः पुराणानि महेश्वरादिकाः शास्त्राणि योगीश्वरदेवमानवाः नागासुरा ब्रह्मगणाश्च जन्तवो रुन्दन्ति वन्दे त्वदरुन्धिराजकम्। मायादवाच्यो मयूरप्रभावो नानाप्रमादं प्रकरोति तेन तस्मान्मयूरेशमधो वदन्ति नमामि मायापतिमासमं तात्। यस्योदराद् विश्वमिदं प्रसूतं ब्रह्माणि तद्वज्जठरे स्थितानि आनन्त्यरूपं जठरं हि यस्यां लम्बोदरं तं प्रणतोऽस्मि नित्यं। जगद्गलाधोज्गणनायकस्य
गजात्मकं ब्रह्मशिरः परेशं तयोश्च योगे प्रवदन्ति सर्वे गजाननं तं प्रणमामि नित्यं दीनार्दवाच्यस्तदहेर्जगच्छ ब्रह्मार्दवाच्यो निगमेषु रम्भः तत्पालकत्वाच्च तयो प्रयोगे हेरम्बमेकं प्रणमामि नित्यम् विश्वात्मकं यस्य शरीरमेकं तस्माच्च वक्त्रं परमात्मरूपं तुण्डं तदेवं हितयो प्रयोगे तं वक्रतुण्डं प्रणमामि नित्यं मातापितायं जगतां परेषां तस्यापि माता जनकादिकं न श्रेष्ठः पदपदन्ते निगमः परेशं तं ज्येष्ठराजं प्रणमामि नित्यं नानाचतुस्तः विविधात्मकेन संयोगरूपेण निजस्वरूपं पूर्वस्य सा पूर्णसमाधिरूपा स्वानन्दनाथं प्रणमामि चातः मनोरथान् पूरयतेह गङ्गे चराचराणां जगतां परेषाम् अतो गणेशं प्रवदन्ति चाचा प्रपूरकं तं प्रणमामि नित्यम् वरैः समस्थापितमेव सर्वं विश्वं तथा ब्रह्मविहारिणा च अतः परं विप्रमुखा वदन्ति वरप्रदं तं वरदं नतोऽस्मि मायामयं सर्वमिदं विभाति मिथ्यास्वरूपं प्रमदायकं च तस्मात् परं ब्रह्म वदन्ति सत्यमेनं परेशं विकटं नमामि चित्तस्य प्रोक्ता मुनिभिः प्रपृथिव्यो नानाविधा योगिभिरेव गङ्गे तासां सदा धारक एष वन्दे चाहं हि धरणीधरमाधिभूतम् विश्वात्मिका ब्रह्ममयी हि बुद्धिः तस्या विमोहप्रदिका च सिद्धिः ताभ्यां सदा केलति योगनादः तं सिद्धिबुद्धिशमधो नमामि असत्यसत्पां यतुरीयनैज जगनिवृत्तिब्रह्माणि विरच्य केलकः सदा स्वयं योगमयेन भाति तमानतोऽहं त्वद ब्रह्मणस्पतिम् अमङ्गलं विश्वमिदं सहात्मभिः अयोगसंयोगयुतं प्रणश्वरं ततः परं मङ्गलरूपधारकं नमामि माङ्गल्यपतिं सुशान्तिदं सर्वत्र मान्यं सकलावभासकं सुज्ञै सुभादावसुभादिपूजितं पूज्यं न तस्मान् निगमादिसम्मतं तं सर्वपूज्यं प्रणतोऽस्मि नित्यं भुक्तिं च मुक्तिं च ददाति तुष्टो यो विघ्नः भक्तप्रियो निजेभ्यः भक्त्या विहीनाय ददाति विघ्नान् तं विघ्नराजं प्रणमामि नित्यं नामार्धयुक्तं कथितं क्रियेते विघ्नेश्वरस्यैव परं रहस्यं सप्तत्रिनाम्नां हृदयं नरो यो ज्ञात्वा परं ब्रह्ममयो भवेदिह इति श्रीमुद्गलपुराणे गणेशहृदयस्तोत्रं सम्पूर्णम्। ओम गं गं गणपतये नमः। ओम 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 गं गणपतये नमः। श्री सुब्रह्मण्य हृदय स्तोत्रम्। अस्य श्री सुब्रह्मण्य हृदय स्तोत्र महामन्त्रस्य अगस्त्यो भगवान् ऋषि अनुष्टुप् चन्दः श्री सुब्रह्मण्यो देवता ओम बीजं स्वाहा सिद्धिः ह्रीं कीलकं श्री सुब्रह्मण्य प्रसाद सिद्ध्यर्थे जपे विनियोगः करन्यासः सुब्रह्मण्याय अंगुष्ठाभ्यां नमः षण्मुखाय अज्जनीभ्यां नमः
व्यक्तिधराय मध्यमाभ्यां नमः षट्कोणसंस्थिताय अनामिकाभ्यां नमः सर्वतोमुखाय कनिष्ठिकाभ्यां नमः तारकान्ताय करतलकरपृष्ठाभ्यां नमः हृदयादिन्यासः सुब्रह्मण्याय हृदयाय नमः षण्मुखाय सरसे स्वाहा व्यक्तिधराय शिखायैव षट्कोणसंस्थिताय कवचाय हुं सर्वतोमुखाय नेत्रत्रयाय वषट् तारकान्तकाय अस्त्राय पट् भूर्भुवस्सुवरोमिति दिग्बन्धः ध्यानं षड्वक्त्रं शिखिवाहनं त्रिनयनं चित्राम्बरालङ्कृतं वज्रं शक्तिमसिम् असिं त्रिशूलाभयं शेषं धनुश्चक्रकम् आस्यं कुक्कुटमङ्कुशं च वरदं दोर्भिर्दधानं सदा ध्यायामीप्सितसिद्धिदं शिवसुतं श्रीद्वादशाक्षं गुहम् लमित्यादिपञ्चपूजां कुर्यात् ईटिकां सत्यलोके सदानन्दे मुनिभिः परिवेष्टितं प्रपच्युर्मुनयः सर्वे ब्रह्माणं जगतां गुरुं भगवन् सर्वलोकेश सर्वज्ञ कमलासना सदानन्दज्ञानमूर्ते सर्वभूतहिते रता बहुधा प्रोक्तमेतस्य गुहस्य चरितं महत् हृदयं श्रोतुमिच्छामः तस्यैव क्रौञ्चभेदिनः ब्रह्म उवाच शृण्वन्तु मुनयः सर्वे गुह्यात् गुह्यतरं महत् सुब्रह्मण्यस्य हृदयं सर्वभूतहितोदयं सर्वार्थसिद्धिदं पुण्यं सर्वकार्यैकसाधनं धर्मार्थकामदं गुह्यं धनधान्यप्रवर्धनं रहस्यमेतद्देवानाम् अधेयं यस्य कस्यचित् सर्वमित्रकरं गोप्यं तेजोबलसमन्वितं प्रवक्ष्यामि हितार्थः वः परितुष्टेन चेतसा हृत्पद्मकर्णिका मध्ये ध्यायेत् सर्वमनोहरम् अधो हृदयं सुवर्णमण्डपं दिव्यं रत्नतोरणराजितं रत्नस्तम्भसहस्रैश्च शोभितं परमाद्भुतं परमानन्दनिलयं भास्वत्पूर्वसमप्रभं देवदानवगन्धर्व गरुडैर्यक्षकिन्नरैः सेवार्धमागतैः सिद्धैः साधैरद्युषितं सदा महायोगीन्द्रसंसेव्यं मन्दारतरुमण्डितं मणिविद्रुमवेदीभिर्महतीभिरुदङ्कितं तन्मध्ये अनन्तरत्नश्रीचटामण्डलशोभितं रत्नसिंहासनं दिव्यं रविकोटिसमप्रभं सर्वाश्चर्यमयं पुण्यं सर्वतः सुपरिष्कृतं तन्मध्ये अष्टदलं पद्मं उज्जदर्कप्रभोदयं निगमागमरोलम्बालम्बितं चिन्मयोदयं दिव्यं तेजोमयं दिव्यं देवताभिर्नमस्कृतं देदीप्यमानं रुचिभिर्विशालं सुमनोहरं तन्मध्ये सर्वलोकेशं जायेत् सर्वाङ्गसुन्दरम् अनन्तादित्यसङ्काशं आश्रिताभीष्टदायकम् अचिन्त्यज्ञानविज्ञानातेजोबलसमन्वितं सर्वायुधधरं दिव्यं सर्वाश्चर्यमयं गुहं महार्घरत्नखचित षट्किरीटविराजितं शशाङ्कार्धकलारम्या स्वभुजन्मौलिभूषणं मङ्गलभ्रूविराजितं विस्तीर्णारुणपद्मश्री विलसद्वादशेक्षणं चारुश्रीवर्णसम्पूर्णमुखशोभाविभासुरं मणिप्रभासमग्रश्रीपुरन्मकरकुण्डलं लसद्दर्पणदर्पाढ्यगण्डस्थलविराजितं दिव्यकञ्चनपुष्पश्रीनासापुटविराजितं मन्दहासप्रभाजालमधुराधरशोभितं सर्वलक्षणलक्ष्मीवृत्कम्बुकन्दरसुन्दरं महानर्गमहारत्नादिव्यहारविराजितं समग्रनागकेयूरसन्नद्धभुजमण्डलं रत्नकङ्कणसम्भास्वत्काराग्रमोषिमुखोज्ज्वलं महामणिकवाटाभा
వట్టస్థల కవాటాభవట్టస్థల విరాజితం అతి గాంభీర్య సంభావ్య నాభీనవసరోరుహం రత్నశ్రీకలితాబద్దాల సన్మధ్య ప్రదేశకం పురత్కనక సంవీత పీతాంబర సమావృతం శృంగారరస సంపూర్ణ రత్నస్తంభోపమోరుకం స్వర్ణకాహలలోకాహలరోచిష్ణో జంఘాయుగళ మండలం రత్నమంజీర సన్నద్ధ రమణీయ పదాంబుజం భక్తాభీష్టప్రదం దేవం బ్రహ్మ విష్ణువాది సంస్తుతం కటాక్షై కరుణాలక్షై శోషయంతం జగత్పతిం చిదానంద జ్ఞానమూర్తిం సర్వలోకప్రియంకరం శంకరస్యాత్మజం దేవం ధ్యాయేచ్చరవణోద్భవం అనంతాదిత్య చంద్రాగ్ని తేజస్సంపూర్ణ విగ్రహం సర్వలోకైకవరదం సర్వవిద్యార్థతత్వకం సర్వేశ్వరం సర్వవిభుం సర్వభూతహితే రతం ఏవం ధ్యాత్వా తు హృదయం షణ్ముఖస్య మహాత్మనః సర్వాన్ కామానవాప్నోతి సమ్యక్ జ్ఞానం చ విందతే శుచౌ దేశే సమాసేన శుద్ధాత్మా చరితాహ్నికః రాముకో యతశ్చిత్తశ్చ జపేత్ హృదయముత్తమం అకృదేవ మునుం జప్వా సంప్రాప్తోచ్యకిలం శుభం ఇదం సర్వాగహరణం మృత్యుదారిద్రనాశనం సర్వసంపత్కరం పుణ్యం సర్వరోగ నివారణం సర్వకామకరం దివ్యం సర్వాభీష్టప్రదాయకం ప్రజాకరం రాజ్యకరం భాగ్యదం బహుపుణ్యదం గుహ్యాద్గుహ్యతరం భూయో దేవానామపి దుర్లభం ఇదంతు నా తపస్కాయ నా భక్తాయ కదాచన నచాశుశ్రూషవేదేయం నమదాంధాయ కర్షిచిత్ తచ్చిష్యాయ కులీనాయ స్కందభక్తిరతాయ చ సతామభిమతాయేదం దాతవ్యం ధర్మవర్ధనం యైదం పరమం పుణ్యం నిత్యం జపతి మానవః తస్య శ్రీ భగవాన్ స్కందః ప్రసన్నో భవతి ధ్రువం ఇది స్కాందపురాణే సుబ్రహ్మణ్య హృదయ స్తోత్రం సంపూర్ణం. ఓం శరవణ భవ. ఓం షణ్ముఖదేవాయ నమః. ఓం శరవణ భవ శరవణ భవ శరవణ భవ శరవణ. ఓం శరవణ భవ. లోకా సమస్తా సుఖినో భవంతు. లోకా సమస్తా సుఖినో భవంతు. లోకా సమస్తా సుఖినో భవంతు. ఓం శాంతి శాంతి శాంతి. స్వస్తి. శ్రీ శివాని గణపతి కార్తికేయ హృదయ స్తోత్రావళిని ఉదయం మధ్యాహ్నం సాయంత్రం వింటూ ఉన్నట్టయితే ఆయురారోగ్య ఐశ్వర్యాభివృద్ధి కలుగుతుంది, సర్వకార్య జయం కలుగుతుంది, శత్రు నాశనం కలుగుతుంది, దారిద్ర విమోచనం కలుగుతుంది, సర్వకార్య సిద్ధి కలుగుతుంది, సదనం దేదీప్యమానంగా ఆనంద ఆయురారోగ్య ఐశ్వర్యాభివృద్ధితో తొలుతూ ఉంటారు. శుభం భూయాత్.